ध्यानम् वन्दे शम्भुमुमापतिं सुरगुरुं वन्दे जगत्कारणम् वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिम् वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियम् वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम् कृपासमुद्रं सुमुखं त्रिनेत्रं जटाधरं पार्वतीवामभागं सदाशिवं रुद्रमनन्तरूपं शिवचिदम्बरेशं हृदि भावयामि। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां। नमः शिवाय साम्बाय सगणाय ससूनवे सनन्दिने सगङ्गाय सवृषाय नमो नमः। महादेवमहेशानं महेश्वरमुमापतिं महासेनगुरुं वन्दे महाभयनिवारणम् ऋणरोगादिदारिद्र्य पापक्षुदपमृत्यवः भयक्रोधमनःक्लेशाः नश्यन्तु मम सर्वदा। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधं विहितमविहितं वा सर्वमेतत्क्षमस्व। जय जय करुणाब्धे श्रीमहादेव शम्भो। महादेव नमस्तेस्तु मन्मथारे नमोऽस्तु ते अमृतेश नमस्तुभ्यम् आश्रितार्थप्रदायिने। वासुदेवः ततः स प्रयतो भूत्वा मम तात युधिष्ठिर प्राञ्जलिः प्राह विप्रऋषिः नाम संग्रहमादितः। उपमन्युः ब्रह्म प्रोक्तैः ऋषिः प्रोक्तैः वेद वेदाङ्गसम्भवैः सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि नामभिः महद्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषिणा तण्डिना भक्त्या कृतैर्वेदकृतात्मना यथोक्तैः साधुभिः ख्यातैः मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभं श्रुतैः सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यैस्तत्परमं स्तोत्रं ब्रह्म प्रोक्तैः सनातनं वक्ष्ये यदुकुलश्रेष्ठ शृणुष्वावहितो मम वरयेनं भवं देवं भक्तस्वं परमेश्वरं तेन ते श्रावयिष्यामि यत्तद्ब्रह्म सनातनं न शक्यं विस्तराकृत्स्त्रं वक्तुं शर्वस्य केनचित् युक्तेनापि विभूतीनाम् अपि वर्षशतैरपि यस्यादिमध्यमां तानि गम्यन्ते न सुरैरपि कस्तस्य शक्नुयाद्वक्तुं गुणान् कार्त्स्न्येन माधव किन्तु देवस्य महतः संक्षिप्तार्थपदाक्षरम् शक्तितश्चरितं वक्ष्ये प्रसादात्तस्य धीमतः अप्राप्य तु ततोऽनुज्ञां न शक्यस्तोतुमीश्वरः यदा तेनाभ्यनुज्ञातः स्तुतोऽधैः स तदा मया अनाधिनिधनास्याहं जगद्योतेर्महात्मनः नाम्नां किञ्चित् समुद्देशं वक्ष्याम्यव्यक्तयोनिनः वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः शृणु नाम्नां च यं कृष्ण यदुक्तं पद्मयोनिना
दशनामसहस्राणि यान्याः प्रपितामहः तानि निमर्थ्य मनसा दध्नो घृतमिवोद्धृतम् गिरेः सारं यथा हेम पुष्पसारं यथा मधु घृतात् सारं यथा मण्डम् तथैतत्सारमुद्धृतम् सर्वपापापहमिदम् चतुर्वेदसमन्वितम् प्रयत्नेनाधिगन्तव्यम् धार्यं च प्रयतात्मना माङ्गल्यं पौष्टिकं चैव रक्षोघ्नं पावनं महत् इदं भक्ताय दातव्यं श्रद्धया नास्तिकाय च नाश्रद्धवानरूपाय नास्तिकाय जितात्मने यश्चाभ्यसूयते देवं कारणात्मानमीश्वरम् स कृष्णनरकं याति सह पूर्वैः सहात्मजैः इदं ध्यानमिदं योगम् इदं ध्येच्यमनुत्तमम् इदं जप्यमिदं ज्ञानम् रहस्यमिदमुत्तमम् यं ज्ञात्वा ह्यन्तकालेऽपि गच्छेत परमां गतिम् पवित्रं मङ्गलं मेध्यं कल्याणमिदमुत्तमम् इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामहः सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत् तदा प्रभृति चैवायमीश्वरस्य महात्मनः तव राज इति ख्यातो जगत्यमरपूजितः ब्रह्मलोकादयं स्वर्गेस्तव राजोऽवतारितः यतस्तण्डिः पुरा प्राप्त तेन तण्डीकृताभवत् स्वर्गाश्चैवात्र भूलोकं तण्डिना ह्यवतारितः सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् निगदिष्ये महाबाहोस्तवानामुत्तमं स्तवम् ब्रह्मणामपि यद्ब्रह्म पराणामपि यत्परम् तेजसामपि यत्तेजः तपसामपि यत्तपः शान्तानामपि यशान्तो द्युलीनामपि याद्युतिः दान्तानामपि यो दान्तो धीमतामपि यो च धीः देवानामपि यो देवः ऋषीणामपि यस्पृशिः यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः रुद्राणामपि यो रुद्रः प्रभवतामपि योगिनामपि यो योगी कारणानां च कारणम् यतो लोकाः सम्भवन्ति न भवन्ति यतः पुनः सर्वभूतात्मभूतस्य हरस्यामित तेजसः अष्टोत्तरसहस्रं तु नाम्नां शर्वस्य मे शृणु यच्छ्रुत्वा मनुजव्याघ्र सर्वान् कामानवाप्स्यसि सर्वान् कामानवाप्स्यसि। ॐ स्थिरस्थाणुः प्रभुर्भीमः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यातः सर्वः सर्वकरो भवः जटीचर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः श्मशानवासी भगवान् खचरो गोजरोर्दनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेषः प्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशाः महात्मा सर्वभूतात्मा विश्वरूपो महाहनुः लोकपालोऽन्तर्हितात्मा प्रसादो नीललोहितः पवित्रं च महांश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूत आदिरादिकरो निधिः सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः चन्द्रसूर्यः शनिः केतुर्ग्रहो ग्रहपतिर्वरः आदिरन्तो लयः कर्ता मृगबाणार्पणो नधः महातपा घोरतपा अदीनो दीनसाधकः संवत्सरकरो मन्त्रः प्रमाणं परमं तपः
योगी योज्यो महाबीजो महारेता महाबलः सुवर्णरेता सर्वज्ञः सुबीजो बीजवाहनः दशबाहुः स्वनिमिषो नीलकण्ठ उमापतिः विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलो गणः गणकर्ता गणपतिर्दिग्वासाः कामयेव च मन्त्रवित्परमो मन्त्रः सर्वभावकरो हरः कमण्डलधरो धन्वी बाणहस्तः कपालवान् अशनीशतघ्नी खड्गी पट्टसी सायुधी महान् स्रवहस्तः सुरूपश्च तेजस्तेजस्करो निधिः उष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तथा दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च शृङ्गालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गङ्गाधारी कपर्द्यपि ऊर्ध्वरेता ऊर्ध्वलिङ्ग ऊर्ध्वशायी नभस्थलः त्रिजटश्चीरवासाश्च रुद्रः सेनापतिर्विभुः नक्तञ्चरोहश्चरश्च थिग्ममन्युः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च व्याघ्रचर्माम्बरावृतः कालयोगी महानाथः सर्वकामश्चतुष्पथः निशाचरः प्रेतराजो भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः महाघोरतपःशूरो नित्यो नीहो निरालयः सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रितः अमर्षणोमर्षणात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो मध्यमस्तथा तेजोपहारी बलः मुदितोऽजितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधवृक्षकर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महाननः विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः तीक्ष्णतापश्च हर्यश्वः सहायः कर्मकालवित् विष्णुप्रसादितो यज्ञः समुद्रो बडवामुखः हुताशनसहायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जन्यो विजयकालवित् ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिखीमुण्डी जटी ज्वाली मूर्तिजो मूर्धगो बली वैष्णवः प्रजवीताळी खेली कालकटङ्कटः नक्षत्रविग्रहमतिः गुणबुद्धिर्लयो गमः प्रजापतिर्विश्वबाहुर्विभागः सर्वतोमुखः विमोचनः सुसरणो हिरण्यकवचोद्भवः मेघजो बलचारी च महीचारोस्तुतस्तथा सर्वतूर्यविनोदी च सर्ववाद्यपरिप्रहः व्यालरूपो गुहावासी ग्रहमाली तरङ्गवित् त्रिदशः कालटक्कर्म सर्वबन्धविमोचनः बन्धनस्त्वसुरेन्द्राणां युधि शत्रुविनाशनः सांख्यप्रसादो दुर्वासाः सर्वसाधुनिषेवितः प्रस्कन्दनो विभागज्ञो ह्यतुल्यो यज्ञभागवित् सर्ववासः सर्वचारी दुर्वासा वासवोमरः हैमो हेमकरो यज्ञः सर्वधारीधरोत्तमः लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः संग्रहो निग्रहः कर्ता सर्वचीरनिवासनः मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपभृत् सर्वकामप्रदश्चैव सर्वदः सर्वतोमुखः आकाशनिर्विरूपश्च निपान्तो ह्यवशः खगः शैद्ररूपोंशुरादित्यो बहुरश्मिसुवर्चसी वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियावासी उपदेशकरोकरः मुनिरात्मा निरालोकः सम्मग्नश्च सहस्रदः
पक्षी च प्लक्षरूपश्च अधिदीप्तो विशाम्पतिः उन्मादो मदनः काको ह्यश्वत्थोऽर्थकरो यशः वामदेवश्च वामश्च प्राग्दक्षिणवुदङ्मुखः सिद्धयोगी महर्षिश्च सिद्धार्थः सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाखश्च षष्टिभागो गवाम्पतिः वज्रहस्तश्च विष्कम्भी चमूस्तम्भन एव च वृत्तवृत्तकरस्तालो मधुर्मधुकलोचनः वाचस्पत्यो वाजसनो नित्यमाश्रितपूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकभृत् निमित्तस्थो निमित्तं च नन्दी नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मा पितामहः चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः इतिहासः सङ्कल्पश्च गौतमोऽथ निशाकरः दम्भो ह्यदम्भो वैदम्भो वश्यो वशकरः कलिः लोककर्ता पशुपतिर्महाकर्ता ह्यनौषधः अक्षरं परमं ब्रह्म बलवान् शक्त एव च नीतिर्ह्यनीतिः शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणोऽथ त्वमित्रजित् वेदकारो मन्त्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वशीकरः अग्निज्वालो महाज्वालो ह्यतिधूम्रो हुतो हविः वृषभः शङ्करो नित्यं वर्चस्वी धूमकेतनः नीलस्तथाङ्कलुब्धश्च शोभनो निरवग्रहः स्वस्तिदस्वस्तिभागश्च भागी भागकरो लघुः उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः कृष्णवर्णसुवर्णश्च इन्द्रियं सर्वदेहिनाम् महापादो महाहस्तो महाकायो महायशाः महामूर्धा महामात्रो महानेत्रो निशालयः महान्तको महाकर्णो महोष्ठश्च महाहनुः महानाशो महाकम्बुर्महाग्रीवश्मशानभाक् महावक्षा महोरस्को ह्यन्तरात्मा मृणालयः लम्बनोलम्बितोष्ठश्च महामायः पयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वो महामुखः महानखो महारोमा महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकरो वृक्षकेतरनलो वायुवाहनः गण्डलीमेरुधामा च देवाधिपतिरेव च अथर्वशीर्षः सामास्य ऋक्सहस्रामितेक्षणः यजुःपादभुजो गुह्यः प्रकाशो जङ्गमस्तथा अमोघार्थः प्रसादश्च अभिगम्यः सुदर्शनः उपकारः प्रियः सर्वः कनकः काञ्चनच्छविः नाभिर्नन्दकरो भावः पुष्करस्थपतिस्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च भूतवाहनसारथिः भस्माशयो भस्मगोप्ता भस्मभूतस्तरूर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लसम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखस्ताम्रोष्ठो ह्यम्बुजालः सुनिश्चलः कपिलः कपिशः शुक्ल आयुश्चैव परोपरः गन्धर्वो ह्यदितिस्तार्क्ष्यः सुविज्ञेयः सुशारदः परश्वथायुधो देवो ह्यनुकारो सुबान्धवः
तुम्बवीणो महाक्रोधो ऊर्ध्वरेता जलेशयः उग्रो वशङ्करो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः स यज्ञारिः स कामारिर्महाधंष्ट्रो महायुधः बहुधा निन्दितः सर्वः शङ्करश्चन्द्रशेखरः अमरेशो महादेवो विश्वदेवः सुरारिहा अहिर्बुद्ध्यानिलाभश्च चेकितानो हरिस्तथा अजैकपाच्च कापाली त्रिशङ्करजितः शिवः धन्वन्तरिर्धूमकेतुस्कन्दो वैश्रवणस्तथा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुरर्यमा सविता रविः उषङ्गश्च विधाता च मान्धाता भूतभावनः विभुर्वणविभावी च सर्वकामगुणावहः पद्मनाभो महागर्भश्चन्द्रवक्त्रो नीलो नलः बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेवः सुखासक्तः सदसत्सर्वशस्त्रवित् कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो वकुलश्चन्दनञ्छदः सारग्रीवो महाजत्रुरलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थः छन्दो व्याकरणोत्तरः सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालः कालो लोकहितस्तरुः साराङ्गो नवचक्राङ्गः केतुमाली सभावनः भूतालयो भूतपतिः अहोरात्रमनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतो ह्यश्वः भोजनः प्राणधारणः धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः गोपाली गोपतिर्ग्रामो गोचर्मवसनो हरिः हिरण्यवाहश्च तथा गुहापालः प्रवेशकः प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपस्राक्तोरतिर्नरः महागीतो महानृत्यो ह्यप्सरो गणसेवितः महाकेतुर्महाधातुर्नैकसानुचरश्चलः आवेदनीय आवेशः सर्वगन्धसुखावहः तोरणस्तारणो वातः परिधीपतिखेचरः संयोगो वर्धनो वृद्धो ह्यतिर्वृद्धो गुणाधिकः नित्य आत्मा सहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः आषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो हरः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापतः शिरोहारिविमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः समाम्नायो समाम्नायः तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः शुभाक्षो बहुकर्कशः रत्नभूतो रक्ताङ्गो महार्णवनिपानवित् मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः आरोहणोधरोहश्च शीलधारी महायशाः सेनाकल्पो महाकल्पो योगो योगकरो हरिः युगरूपो महारूपो महानागहनो वदः न्यायनिर्वपणः पादः पण्डितो ह्यचलोपमः बहुमालो महामालः शशिहरिसुलोचनः विस्तारो लवणः कूपः त्रियुगः सफलोदयः त्रिलोचनो विषण्णाङ्गो मणिविद्धो जटाधरः
बिन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सहः निवेदनस्तुखा जातः सुगन्धारो महाधनुः गन्धपाली च भगवान् उत्थानः सर्वकर्मणाम् मन्थानो बहुलो वायुः सकलः सर्वलोचनः तलस्थालः करस्थाली ऊर्ध्वसंहननो महान् छत्रं सुछत्रो विख्यातो लोकः सर्वाश्रयः क्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षः ककुभो वज्री शतजिह्वः सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गळः ब्रह्मदण्डविनिर्माता शतघ्निपाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्म ब्रह्मविद्ब्रह्मणो गतिः अनन्तरूपश्चैकात्मा तिग्मतेजा स्वयंभुवः ऊर्ध्वगात्मा पशुपतिः वातरंहा मनोजवः चन्दनी पद्मनालाग्रः सुरभ्युत्तरणो नरः कणिकारमहास्रग्वी नीलमौलिः पिनाकभृत् उमापतिरुमाकान्तो जाह्नवीभृदुमाधवः वरो वराहो वरदो वरेण्यः सुमहास्वनः महाप्रसादो दमनः शत्रुः श्वेतपिङ्गलः प्रीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत् सर्वपार्श्वमुखस्त्रक्ष्यो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साध्यर्षिर्वसुरादित्यो विवस्वान् सवितामृतः व्यासः सर्गस्सु संक्षेपो विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षः संख्यासमापनः कलाकाष्ठालवामात्रा मुहूर्ताः क्षपाक्षणाः विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यः सुनिर्गमः सदसद्व्यक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् निर्वाणं ह्लादनश्चैव ब्रह्मलोकः परागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवादिदेवो देवर्षिः देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवतासुरमहेश्वरः सर्वदेवमयो चिन्त्यो देवात्मा आत्मसम्भवः उद्भित्त्रिविक्रमो वैद्यो विरजो नीरजो मरः ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधो प्रवरः सूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्री प्रासानां प्रभवो व्ययः गुहः कान्तो निजः सर्गः पवित्रं सर्वपावनः शृङ्गी शृङ्गप्रियो बभ्रू राजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धभूतार्थो चिन्त्यः सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्म भक्तानुग्रहकारकः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् यथा प्रधानं भगवान् इति भक्त्या स्तुतो मया यं न ब्रह्मादयो देवा
विदुस्तत्त्वेन न ऋषया स्तोतव्यमर्च्यं वन्द्यं च कस्तोष्यति जगत्पतिं भक्त्या त्वेवं पुरस्कृत्य मया यज्ञपतिर्विभुः ततोऽभ्यनुज्ञां सम्प्राप्य स्तुतो मतिमतांवरः शिवमेभिस्तुवन् देवं नामाभिः पुष्टिवर्धनः नित्ययुक्तः शुचिर्भूतः प्राप्नोत्यात्मानमात्मना एतद्धि परमं ब्रह्म परं ब्रह्माधिगच्छति ऋषयश्चैव देवाश्च स्तुवन्त्येतेन तत्पराः स्तूयमानो महादेवः तुष्यते नियतात्मभिः भक्तानुकम्पी भगवान् आत्मसंस्थाकरो विभुः तथैव च मनुष्येषु ये मनुष्याः प्रधानतः आस्तिकाः श्रद्दधानाश्च बहुभिर्जन्मभिस्तवैः भक्त्या ह्यनन्यमीशानं परं देवं सनातनं कर्मणा मनसा वाचा भवेनामिततेजसः शयाना जाग्रमाणाश्च व्रजन्नुपविशंस्तथा उन्मिषन्निमिषंश्चैव चिन्तयन्तः पुनः पुनः शृण्वन्तः श्रावयन्तश्च कथयन्तश्च ते भवम् स्तुवन्तस्तूयमानाश्च तुष्यन्ति च रमन्ति च जन्मकोटिसहस्रेषु नानासंसारयोनिषु जन्तोर्विगतपापस्य भवे भक्तिः प्रजायते उत्पन्ना च भवे भक्तिः अनन्या सर्वभावतः भाविनः कारणं चास्य सर्वमुक्तस्य सर्वदा एतद्देवेषु दुष्प्रापं मनुष्येषु न लभ्यते निर्विघ्ना निर्मला रुद्रे भक्तिरव्यभिचारिणी तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणाम् येन यान्ति परां सिद्धिं तद्भागवतचेतसः ये सर्वभावानुगताः प्रपद्यन्ते महेश्वरम् प्रसन्नवत्सलो देवः संसारात्तान् समुद्धरेत् एवमन्ये निकुर्वन्ति देवाः संसारमोचनम् मनुष्याणामृते देवं नान्या शक्तिस्तपोबलम् इति तेनेन्द्रकल्पेन भगवान् सदसत्पतिः कृत्तिवासः सुतः कृष्णतण्डिना शुभबुद्धिना स्तवमेतं भगवतो ब्रह्मा स्वयमधारयत् गीयते च स बुध्येत ब्रह्मशङ्करसन्निधौ इदं पुण्यं पवित्रं च सर्वदा पापनाशनं योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा एवमेतत्पठन्तेय एकभक्त्या तु शङ्करम् यागतिः साङ्ख्ययोगानां व्रजन्ते तां गतिं तथा स्तवमेनं प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्दमेकं चरेद्भक्तः प्राप्नुयादीप्सितं फलम् एतद्रहस्यं परमं ब्रह्मणो हृदि संस्थितम् ब्रह्मा प्रोवाच शक्राय शक्रः प्रोवाच मृत्यवे मृत्युः प्रोवाच रुद्रेभ्यो रुद्रेभ्यस्तण्डिमागमत् महता तपसा प्राप्तः तण्डिना ब्रह्मसद्मनि तण्डिः प्रोवाच शुक्राय गौतमाय च भार्गवः वैवस्वताय मनवे गौतमः प्राह माधव नारायणाय साध्याय मनुरिष्टाय धीमते यमाय प्राह भगवान् साध्यो नारायणोच्युतः नाचिकेताय भगवान् आह वैवस्वतो यमः मार्कण्डेयाय वार्ष्णेय नाचिकेतोऽभ्यभाषत मार्कण्डेयान्मया प्राप्तो नियमेन जनार्दन तवाप्यहममित्रघ्न स्तवं दध्यां ह्यविश्रुतम् स्वर्गमारोग्यमायुष्यं
धन्यं वेदेन संमितम् नास्य विघ्नं विकुर्वन्ति दानवा यक्षराक्षसाः पिशाचा यातु धानां वा गुह्यका भुजगा अपि यः पठेत् शुचिः पार्थ ब्रह्मचारी जितेन्द्रियः अभग्नयोगो वर्षं तु सोऽश्वमेधफलं लभेत्।